कृत्वा च प्रपद्ये योः प्रपद्येः प्रमाणाद्यापद्येः चक्षुषे प्रपद्ये वन्द्यो सहयोम प्रियः प्राणो यमेच्छा चित्रं यदृतं न हृतयमिदं दधातु शन्नो भवति वनस्पतिः। ॐ भूर्भुवः ॐ कयानश्च भूतिः सदा भासकः कयानश्च बुधवार्तः ॐ कयानश्च मोदमितः समः सत्यस्त्रासरसः अदतो जीवस्वविकुम्म अद्यतीयतमदखाः समुदिदं कयापनिस्तम्भाचितः योस्तधारान्द्ररुद्रसिद्धं रजती सन्नो अस्तुश्च प्रदेशो सन्नमित्रो वरुणः सन्नो भक्तभर्तरः सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुविक्रमः सन्नो वात पवतागं पवतः सन्नः सूर्यः सन्नकनिश्चितः पवनजगन्नः हरि ओं नमः। आहरणे सञ्च शरीरात्रिः प्रातभूयतां सन् इन्द्रादिभवतः भवे सन्नीन्द्रः वरुणः प्रातजुग्रा सन्नीन्द्राभूताः वाचो सन्मित्रशस्यो सन्नो देवीरविष्टया आपो भवन्तु पीतया सन्नो देवीरविष्टया आपो भवन्तु पीतये सोरभिं सुभञ्जुनः सोमपृथिवीयावनिवतिं देशिं यच्चातसन्ततः पोतिष्ठाः भवतु उज्ये भातां महोनचक्षसे यो वसुपुत्रां महतेन उषातिरेव मातरः। ॐ तस्मारकं नावेन विचते आपोजनः जातः प्राह शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वं शान्ति शान्तिरेव शान्ति सामा शान्तिरेधि। देवतवित्तमाजीमत्र सर्वाणि भूतमीमे समाचित्तान् मन्त्रस्यार्घवहारितभूतसमुच्यते मित्रस्य चक्षुषा समीक्षामहे। हे ज्योतिरादित्यं भक्ते सदृशब्राह्मण नमस्तेस्तु रोहितनिष्ठे नमस्तो संयमेन पापकोस्माकपाभ्यां शिवे भव नमस्तेस्तु विद्योदारचन्दनमे नमस्ते भगवान् पुनस्वामिहसे यतो यतः समीहसे ततो न वयं कुरु सन्ने कुरुदाभ्यो वयं न प्रसिद्धः सुमित्रीयान् आपो हृदयः सन्तु माध्यातां श्रुतेन सतं मा विक्रः तच्छतो राजतं मा हितो पश्येम सरदः सतं जीवेद सरदं सता सरदं शतप्रविद्धां सरदः शतमदीनागुं श्यामदः सरदः शतभूया सरदः सदाता यदि हृदपाठै सन्ताध्याय वयं महं स्वस्ति नेन्द्रो बृहस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो वरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्या पयोपदीषु पयो दिव्यन्तरिक्षे भो पयोधः पयस्वती प्रदिशन्नः सन्तु मह्यम्। ॐ विष्णुरदातमसि विष्णु सन्नप्रो विष्णु सूर्यरसि विष्णु ध्रुवोऽसि वैष्णवमसि विश्ववेता त्वा। ॐ अस्मिन् अग्निदेवताः वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता देव विश्वे देवा देवता बृहस्पति देवता इन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भविनाथ भवे भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कल्पिकर्णाय नमो बल्बिकर्णाय नमो बालाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोर्मनाय नमः। अघोरेभ्यो अथ घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वेश्वरेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्राह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ शिवो नामास्मि स्वदाधीति स्वे पिता नमस्तेस्तु नामगुणः निर्मतया समुखो नन्यादा प्रदानयाय रसोऽस्याजात्वा सपितं सम्प्रदाय। ॐ विश्वस्तनानि देव सवितदुरोरुद्रासुरः यद्यातमास्म। ॐ दैवचन्द्रविदो जातेन वृत्तेचां प्रयोजो येति निरुद्रा तत्पुरुषाय वचन यदितं वासासुवः। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः। वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः ब्रह्मा शान्ति सर्वगुं शान्ति शान्तिरेव शान्ति श्यामा शान्तिरेधि। ॐ सर्वेषां वा एकवेदानां भूम्रसो यश्चादहवेकाम्बते देताडविघ्नसेमीं सिद्धापसिद्धतेः। ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टा सुशान्तिर्भवतु सर्वारिष्टा शान्तिर्भवतु। यदे स्वस्ति प्रार्थना मन्त्रायाः यदि रुद्रष्टाध्यायः समाप्तः तदक्षरं तद्भ्रष्टं मात्राहीनं च यद् भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वरः। अनेन कृतेन श्री रुद्राभिषेककर्मणः श्री भवानी शङ्कर महारुद्रः कुलन्तां नमः। ॐ तत्सत् श्री शाम्ब सदाशिवार्पणमस्तु। नमः पार्वती पतये शिवा हर हर महादेव हर काल हर कष्टार दुःखार दारिद्र हर मन्दं महादेव शंभो। आगे से बंद करके और तब चढ़ा दीजिए। श्री गौरी शंकराभ्याम नमो नमः। हर हर महादेव।